Namo Namaha Sarvebhyah. Greetings to all of you. Welcome back to the Sanskrit Sahakari Stories narration series. In this video, I will cover a few more stories selected for their shorter length. If you have watched the first video, you already know how short stories help us learn Sanskrit through listening and reading. They also make it easier to understand grammar and context. As mentioned earlier, Sanskrit is a sound-based language with a perfect one-to-one match between letters and sounds. So please pay close attention to pronunciation as I read each story, first without Sandhi and then with Sandhi. The English meaning will appear on the screen. Please pause and read it on your own. I also request you to read both versions of each story aloud. Reading aloud improves both fluency and understanding. I'm going to read you story number 6, Trishitah Kakah, the thirsty crow. Without Sandhi. एकः काकोऽस्ति सः काकस्तृषितोऽस्ति तस्य बहुपिपासा भवति जलं पातव्यमितीक्षा भवति काको जलस्यान्वेषणं करोति अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति कुत्रापि जलं नास्ति काको अग्रे अग्रे गच्छति दूरे एकं घटं पश्यति काकस्य बहु सन्तोषो भवति सः घटस्य समीपं गच्छति घटस्योपर्युपविशति पश्यति घटे जलमस्ति परन्तु स्वल्पं जलमस्ति काको जलं पातुं न शक्नोति किं करोमीति चिन्तयति स काको बुद्धिमान् अस्ति सोऽन्यत्र गच्छति शिलाखण्डमानयति घटे पूरयति पुनः गच्छति शिलाखण्डमानयति पूरयति एवमेव बहुवारः करोति जलम् उपर्युपर्यागच्छति जलं बहिरागच्छति काकस्य बहु सन्तोषो भवति सः जलं पिबति आनन्देन जलं पिबति अनन्तरं दूरं गच्छति काको चतुरोऽस्ति खलु वित् सन्धि एकः काकः अस्ति सः काकः तृषितः अस्ति तस्य बहु पिपासा भवति जलं पातव्यम् इति इच्छा भवति काकः जलस्य अन्वेषणं करोति अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति कुत्र अपि जलं न अस्ति काकः अग्रे अग्रे गच्छति दूरे एकं घटं पश्यति काकस्य बहु सन्तोषः भवति सः घटस्य समीपं गच्छति घटस्य उपरि उपविशति पश्यति घटे जलम् अस्ति परन्तु स्वल्पं जलम् अस्ति काकः जलं पातुं न शक्नोति किं करोमि इति चिन्तयति सः काकः बुद्धिमान् अस्ति सः अन्यत्र गच्छति शिलाखण्डम् आनयति घटे पूरयति पुनः गच्छति शिलाखण्डम् आनयति पूरयति एवम् एव बहुवारः करोति जलम् उपरि उपरि आगच्छति जलं बहिः आगच्छति काकस्य बहु सन्तोषः भवति सः जलं पिबति आनन्देन जलं पिबति अनन्तरं दूरं गच्छति काकः चतुरः अस्ति खलु
Story number 7. Vanaro Makarascha, the monkey and the crocodile. Without Sandhi, एकस्मिन् नदीतटे जम्बूवृक्षोऽस्ति तस्मिन्नेको वानरो वसति स नित्यं मधुराणि जम्बूफलानि खादति तस्यां सरितायामेको मकरोऽपि वसति स वानरस्य मित्रमस्ति वानरो मकरायापि मधुराणि जम्बूफलानि यच्छति एकदा मकरः स्वभार्यायै फलानि ददाति मकरस्य जाया फलानि खादति सा चिन्तयति यः प्रतिदिनं मधुराणि जम्बूफलानि भक्षयति तस्य हृदयं कीदृशं सा मकरं कथयति अहं वानरस्य हृदयम् इच्छामि ततो मकरः सरितायास्तटमागच्छति वानरेण स सरिताया जले तरति मार्गे स कथयति मम भार्या तव हृदयमिच्छति चतुरः प्लवङ्गमः शीघ्रं भाषते मम हृदयत्वहं वृक्षे स्थापयामि अतस्तत्र मम शीघ्रं गमनमावश्यकम् मूर्खो मकरस्तथाचरति तथा शाखामृगः सत्वरं वृक्षस्य विटपमारोहति तथा स भाषते मूर्खोऽपि हृदयं शरीरात् पृथग् वर्तते अद्यावयोर्मैत्री समाप्तिमागच्छति. वित्सन्धि वानरः मकरः च एकस्मिन् नदीतटे जम्बूवृक्षः अस्ति तस्मिन् एकः वानरः वसति सः नित्यं मधुराणि जम्बूफलानि खादति तस्यां सरितायाम् एकः मकरः अपि वसति सः वानरस्य मित्रम् अस्ति वानरः मकराय अपि मधुराणि जम्बूफलानि यच्छति एकदा मकरः स्वभार्यायै फलानि ददाति मकरस्य जाया फलानि खादति सा चिन्तयति यः प्रतिदिनं मधुराणि जम्बूफलानि भक्षयति तस्य हृदयं कीदृशं सा मकरं कथयति अहं वानरस्य हृदयम् इच्छामि ततः मकरः सरितायाः तटम् आगच्छति वानरेण सह सरितायाः जले तरति मार्गे सः कथयति मम भार्या तव हृदयम् इच्छति चतुरः प्लवङ्गमः शीघ्रं भाषते मम हृदय तु अहं वृक्षे स्थापयामि अतः तत्र मम शीघ्रं गमनम् आवश्यकम् मूर्खः मकरः तथाचरति तथा शाखामृगः सत्वरं वृक्षस्य विटपम् आरोहति ततः सः भाषते मूर्खः अपि हृदयं शरीरात् पृथक् वर्तते अद्य आवयोः मैत्री समाप्तिम् आगच्छति. Story number 8. Simaha Shashikascha, the Lion and the Rabbit. Without Sandhi, एकः सिंहोऽस्ति तस्याभिधानं भासुरकोऽस्ति स प्रतिदिनम् अनेकान् मृगान् हन्ति एकदा सर्वे मृगास्तस्य समीपे गच्छन्ति वदन्ति च हे मृगराज त्वम् अनेकान् मृगान् प्रतिदिनं हंसि त्वं तान् न मारय प्रतिदिनं क्रमेणैको मृगः स्वमेव समीप आगच्छति
तमेव खाद तृप्तो भव। सिंहः प्रतिवदत्येवमस्तु तथा प्रतिदिनमेको मृगस्तत्रागच्छति सिंहस्तं खादति। एकदा शशकस्य वारोऽस्ति स मार्गे कूपं पश्यति स सिंहस्य समीपे गच्छति वदति च हे वनराज वन एकोऽन्यः सिंहस्ति स कथयत्यहं वनराजो न तु भासुरघः। भासुरघो यदा तदा कर्ण्यति तदा सा कुप्यति तदा तं सिंहं कूपं नयति। भासुरघः कूपे स्वप्रतिबिम्बं पश्यति स चिन्तयति यत् कूपेऽन्यः सिंहोऽस्ति अहं तं हन्मि स कूपे कूर्दति स्वयं नश्यति च। अतः प्रज्ञाः कथयन्ति बुद्धिर्यस्य बलं तस्य निर्बुद्धेस्तु कुतो बलम्। वने सिंहो मदोन्मत्तः शशकेन निपातितः। विविध संधि। सिंहः शशकः च। एकः सिंहः अस्ति तस्य अभिधानं भासुरकः अस्ति। सः प्रतिदिनम् अनेकान् मृगान् हन्ति। एकदा सर्वे मृगाः तस्य समीपे गच्छन्ति वदन्ति च हे मृगराज त्वम् अनेकान् मृगान् प्रतिदिनं हंसि त्वं तान् न मारय। प्रतिदिनं क्रमेण एकः मृगः स्वयम् एव समीपे आगच्छति तम् एव खाद तृप्तः भव। सिंहः प्रतिवदति एवमस्तु तथा प्रतिदिनम् एकः मृगः तत्र गच्छति सिंहः तं खादति। एकदा शशकस्य वारः अस्ति स मार्गे कूपं पश्यति सः सिंहस्य समीपे गच्छति वदति च हे वनराज वने एकः अन्यः सिंहः अस्ति सः कथयति अहं वनराजः न तु भासुरकः। भासुरकः यदा तत् आकर्णयति तदा सः कुप्यति तदा तं सिंहं कूपं नयति। भासुरकः कूपे स्वप्रतिबिम्बं पश्यति सः चिन्तयति यत् कूपे अन्यः सिंहः अस्ति अहं तं हन्मि सः कूपे कूर्दति स्वयं नश्यति च। अतः प्रज्ञाः कथयन्ति बुद्धिः यस्य बलं तस्य निर्बुद्धेः तु कुतः बलम्। वने सिंहः मदोन्मत्तः शशकेन निपातितः। Story number 10. Koruk, meaning who is free from disease, who is healthy. Without sandhi. एकः पक्षी अस्ति स आकाशेऽत्र तत्र गच्छति सः पुनः पुनः वदति कोरुक् कोरुक् को निरोगो भवति। पक्षी द्वारं द्वारम् अटति एकमेव प्रश्नं पृच्छति जना उपहासं कुर्वन्ति कोऽपि उत्तरं न ददाति। पक्षी निराशो भवति स वनं गच्छति वृक्ष उपविशति च वृक्षस्याधो वैदिको वाग्भटोऽस्ति। पक्षी पुनः वदति कोरुक् इति। वाग्भट्टः शृणोति स वदति
हितभुङ् मृतभुक् कृतभुक् इति अर्थोऽस्ति। यो हितकारी भोजनं करोति, यो मितं भोजनं करोति, यो ऋतुथा भोजनं करोति, स एव निरोगो भवति इति। सन्तुष्टः पक्षी ऋषिसमीपमागच्छति, सः ऋषिं नमति, अनन्तरं स्वस्थानं गच्छति। वित्सन्धि कः अरुक् एकः पक्षी अस्ति, सः आकाशे अत्र तत्र गच्छति, सः पुनः पुनः वदति, कः अरुक् कः अरुक् कः निरोगः भवति। पक्षी द्वारं द्वारम् अटति, एकम् एव प्रश्नं पृच्छति, जनाः उपहासं कुर्वन्ति, कोऽपि उत्तरं न ददाति। पक्षी निराशः भवति, सः वनं गच्छति, वृक्षे उपविशति च। वृक्षस्य अधः वैदिकः वाग्भटः अस्ति। पक्षी पुनः वदति, कः अरुक् इति। वाग्भटः शृणोति, सः वदति, हितभुक् मितभुक् ऋतुभुक् इति। अर्थः अस्ति, यः हितकारी भोजनं करोति, यः मितं भोजनं करोति, यः ऋतुथा भोजनं करोति, सः एव निरोगः भवति इति। सन्तुष्टः पक्षी ऋषिसमीपम् आगच्छति, सः ऋषिं नमति, अनन्तरं स्वस्थानं गच्छति। Jayatu Samskritam. Victory be to Sanskrit scholarship.